न तेषां जायते किंचित् शुभं रणसंकटे नापदं तस्य पश्यामि शोकदुःखभयं नहि येस्तु भक्त्या स्मृतानूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान् न संशयः चामुंडा वाराही महिषासना ऐन्द्री गज समारूढ़ा वैष्णवी गरुड़ासना माहेश्वरी वृखारूढ़ा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृखवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरण भूषिता इत्येता मातरः सर्वा सर्वयोग समन्विता नानाभरण सौभाढ्या नाना रत्नोपशोभिता दृश्यन्ते रथमारूढ़ा दिव्या क्रोध समाकुला शंखं चक्रं गदां शक्तिं हलं चामुशलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सार्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यावधानित्थं देवानां हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्ष्य शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामिन्द्री अग्नेयाम् अग्निदेवता दक्षिणे वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्याम् उदित्यं पात कौमारी ऐसन्यां शूलधारिणी ऊर्ध्वं ब्रह्मणि रक्षेदस्तात् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा सौवाहना जया मे चाग्रता पातु विजया पातु पृष्ठतः अदितावां पार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतिनी रक्षेत् उमा मूर्धनि व्यवस्थिता मालाधरी ललाटे च भ्रो रक्षेत् यशस्विनी त्रिनेत्रा च भ्रोर्मध्ये यं घण्टा च नासिके शंखिनी चक्षुषोर्मध्ये स्रोतोर्द्वारवासिनी कपोलोकालिका रक्षेत् कारणमूले तु शांकरी नासिकायां सुगंधा च उत्तरोष्ठे च चर्चिका अधरे च मृत्कलायां जिह्वायां च सरस्वती दंतां रक्षतु कौमारी कंठदेशे च चंडिका घंटिकां चित्रघंटा च महामाया च तालुके कामाक्षी चिम्बुकं रक्षेत् वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वैकंठे स्कंधयो खड्नी रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अंबिका चांगुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेत् महादेवी मनः शोक विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढं बुधे काट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जंघे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादांगुली रक्षेत् पादाधस्थलवासिनी नखान् दृष्टा कराली च केशाश्चैवोर्ध्वकेशिनी रोमकोपे सुकोवेरी तुचं वागीश्वरी तथा रक्तमज्जावसा मांस्थान स्थित मेदांसि पार्वती अंतराणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूड़ामणिस्तथा ज्वालामुखी नखज्वाला भेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां क्षत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्षेर्मे धर्मधारिणी प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रश्मश्चैवं रक्षेत् नारायणी सदा आयु रक्षतु वाराही धर्म रक्षतु वैष्णवी यशा कीर्तिं च लक्ष्मीं च धन विद्यां च चक्रिणीं गोत्रम् इन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेत् महालक्ष्मी भार्यां रक्षतु भैरवी पंथानं सुखता रक्षेत् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया रक्षाहीनं स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदि क्षेक्षुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्र अर्थलाभस्य विजया सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परम ऐश्वर्यमतुलं प्राप्ते भूतले पुमान् निर्भयो जायते मर्त्याः संग्रामे पराजितः त्रैलोक्ये तु भवेत् पूज्या कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् या पठेत् प्रेतो नित्यं तु सद्यं श्रद्धयान्वितः देवी कला भवेत् तस्य त्रैलोक्येषु पराजितः जीवेत् वर्षतं साग्रं मपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यदि स्वम् अभिचाराणि सर्वाणि मन्त्रेन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपि देशिकाः सहजा कुलजा माला डाकिनी साकिनी तथा अंतरिक्ष चराघोरा डाकिन्यश्च महाबला ग्रहभूत पिशाचाश्च यक्ष गंधर्व राक्षसाः ब्रह्मराक्षस बेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डित भूतले जपेत् सप्ततीं चण्डीं कृत्वा तु कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं
प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ओम देव्याः कवचं देव्यार्पणमस्तु दुर्गायै नमः। ओम अस्य श्री अर्गला स्तोत्र मंत्रस्य विष्णु ऋषिः अनुष्टुप् छन्दः श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ओम नमश्चण्डिकायै। मार्कण्डेय उवाच ओम जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभविद्राविधात्रिवर्दे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशि भक्तानां सुखते नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवदे देवी चण्डमुण्ड विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि दिशो जहि बन्धिताङ्घ्रिवे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्त्य रूप चरते सर्वशत्रु विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सततं ये त्वामर्यञ्चन्ति भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि विधेहि दुसतां नासं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि दिशो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियं रूपं देहि जयं देहि सुरासुरशिरो रत्न निघृष्ट चरणेऽम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचंड दैत्यतर्पघ्ने चंडिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुते रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि इंद्राणी पत्सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचंड दोरदंड दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्त जनोत्ताम दत्तानंदोदयंबिके रूपं देहि जयं देहि यशो देहि दिशो जहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सतु सप्तशतीं संख्यां वरमाप्नोति। ओम देव्याः अर्गला स्तोत्रं देव्यार्पणमस्तु। महाकाल्यै नमः महालक्ष्म्यै नमः महासरस्वत्यै नमः। अथ कीलकम्। ओम अस्य श्री कीलक मंत्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ओम नमश्चण्डिकायै। मार्कण्डेय उवाच ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेयः प्राप्ति निमित्ताय नमः सोमार्थधारिणे सर्वमेतद्दुजानीयान् मंत्राणाम् अभिकीलकम् सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्धन्तुच्चाटनादीनि वस्तूनि सकलानि अपि एतेन स्तुवतां देवीं स्तोत्रमात्रेण सिद्ध्यति न मन्त्रौ नौपदं तत्र न किञ्चित् विविद्यते विना जाप्येन सिद्धेत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकसङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तत्र गुप्तं चकार सा समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यायां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैका प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां नित्यं जपति संस्फुटं ससिद्धः सगणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यतस्तस्य भयं क्वापि ह जायते नापि मृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्यैव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललना जने
तत्प्रसादम् प्रसादेन तेन जाप्यिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिपरो मोक्षः स्तूयते सा न किं जनैः। ॐ देव्याः कीलकस्तोत्रं देव्यार्पणमस्तु महाकाल्यै नमः लक्ष्मै नमः सरस्वत्यै नमः। अथ वेदोक्तरात्रिसूक्तम् ॐ रात्रीत्याद्यष्टर्चस्य सूक्तस्य कुशिकः सौभरो रात्रिर्वा भरद्वाजो ऋषिः रात्रिर्देवता गायत्री छन्दः देवी माहात्म्यपाठे विनियोगः। ॐ रात्रि व्यख्यदायति पुरुत्रादि व्यक्षभिः विश्वा अधिश्रियोधित ओर्वप्रा अमर्त्यानिवतो देव्युद्युतः ज्योतिषा बाधते तमः निरुसुसारमस्कृतोषसं देव्यायति अपेदुहासते तमः। सानो अद्य यस्यां वयं नितेयामन्न विक्ष्महि वृक्षेण वसतिं वयः निग्रामासो अभिक्षत निपद्वन्तो निपक्षिणः निसेनासश्चिदर्थिनः यावया वृकं यवस्तेन मूर्मे अथानः सुतरा भव उपमां पश्यन्ति वसन्तमा कृष्णा व्यक्ममवस्थितौ सा वृणेस्तु दुहितर्दिवः रात्रिस्तोमं न जिज्ञसे। ॐ देव्यार्पणमस्तु। अथ तन्त्रोक्तरात्रिसूक्तम् ॐ विश्वेश्वरीं जगद्धात्रीं स्थितसंहारकारिणीं निद्रां भगवतीं विष्णो अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वखट्कारः सुरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वया सावित्री त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा च स्थितरूपा च पालने तथा संहृतरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभावनी कालरात्रिर्महारात्रिः मोहरात्रिश्च दारुणा त्वं स्त्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्ति शान्तिरेव च खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभिस्तुति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद् वस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत् सृष्टा जगत्पात्यत्यो जगत् सोऽपि निद्रावसन्नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणम् अहमीशानम् एव च कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् प्रबोधं च जगत्स्वामी स्वैरुदारैर्देवी संस्तुता मोहयैतो दुराधर्षा वसुरो मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधस्य क्रियतामस्य हन्तुमेतो महासुरो। ॐ रात्रिसूक्तं देव्यार्पणमस्तु। अथ देव्यथर्वशीर्षम् ॐ सर्वै वै देवा देवीमुपतस्थुः काशितुं महादेवीति सा ब्रवीत अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं च जगत् शून्यं च अहमानानन्दो नानन्दो अहं विज्ञाना विज्ञाने अहं ब्रह्मा ब्रह्माणि वेदितव्ये अहं पंचभूतानि न पंचभूतानि अहमखिलं जगत् वेदोऽहं वेदोऽहं विद्याहं विद्याहं अजाहं नजाहं अधश्चोर्ध्वं चतुर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यरुत्ते विश्वे देवै अहं मित्रा वरुणाबुभो बिभर्मि अहमिन्द्राग्नि अहमश्विनाबुभौ अहं सोमं तुष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं गहमाणमुत प्रजापतिं दधामि अहं दधामि द्रविणं भविष्मते सुप्राप्ये यजमानाय सुन्वते अहं राष्ट्रे संगमनी वसूनां चिकितुषी प्रथमं यज्ञानाम् अहं सुवे पितरमस्य मूर्धन्मं योऽपिरस्वन्तः समुद्रे य एवं वेद सा देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गादेवीं शरणं प्रपद्यामहे सुरान्नासयित्र्यै ते नमः
देवीं वाचमजनयन्त देवास्तां विश्वरूपाः बसवो वदन्ति सा नो मन्द्रे समूर्जं दुहाना धेनुर्वागस्मानुपसुष्टुतयितु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीम् अदितिं दक्षतुहितरं नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ति च धीमहि तन्नो देवी अदितिर्हजनिश्च दक्षताया दुहिता तव तां देवा अन्वाजयन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहा हसा मातरिस्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुच्चैसा विश्वमातादिविद्योम एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातर्स्मान् पाहि सर्वतः सैषास्तु भगवः वसवः सैषेकादशः रुद्रः सैषा द्वादश आदित्याः सैषा विश्वे देवाः सोमपाश्च सैषा यातु धान्या असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषः ग्रहनक्षत्रज्योतिषीं कलाकाष्ठादिकालरूपिणीं तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियतिकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसूतस्मान् षष्ठं वक्त्रसमन्वितं सूर्यो वाम स्तोत्रबिन्दु संयुक्तष्टा तृतीयकः नारायण बिच्चे नवार्णकोर्णः स्यान् महानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभाम् पाशाङ्कुशधरा सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुधां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गा प्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते यज्ञेया यस्याः अन्तो न लभ्यते तस्मात् उच्यते अनन्ता यस्याः लक्ष्यं नोपलक्ष्यते तस्मात् उच्यते अलक्ष्या यस्याः जननं लोपलभ्यते तस्मात् उच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मात् उच्यते अनैका अत एवोच्यते अज्ञेयानन्ता लक्षाजैकानैकेति मंत्राणां मातृका देवी सप्तानां ज्ञानरूपिणीं ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणीं यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदम् अथर्वशीर्षं योधीते सा पंचार्थर्वशीर्ष जप फलमाप्नोति इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति शतलक्षं प्रजाप्त्वापि सोर्चां सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुनश्चार्याविधि स्मृता दशवारं पठेत् यस्तु सद्यः पापै प्रमुच्यते महादुर्गाणि तरति महादेव्याः प्रसादतः सायं धीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रभुञ्जानो अपापो भवति निशीथे तुरीय संध्यायां जप्त्वा वाक् सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमास्विन्यां महादेवीं सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इति उपनिषद ओम देव्यार्पणमस्तु। एस्ट्रो तक ऐप पर आपको मिलेगा भविष्य से जुड़े हर सवाल का जवाब। डाउनलोड कीजिए एस्ट्रो तक ऐप और चुटकी में जुड़िए इंडिया के बेस्ट एस्ट्रोलॉजर से।